ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः। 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 ग्रहाणामादिरादित्यो लोकलक्षणकारकः
लोकलक्षणकारक विषमस्थां सम्भूतां पीडां दहतु मे रविः। ग्रहाणामादिरादित्यो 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 लोकलक्षणकारक
विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः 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 विषमस्थां सम्भूतां
पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः
ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थां सम्भूतां पीडां दहतु मे रविः। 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 ग्रहाणामादिरादित्यो
लोकलक्षणकारका विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारका विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारका विषमस्थां सम्भूतां पीडां दहतु मे रविः ग्रहाणामादिरादित्यो लोकलक्षणकारका विषमस्थां सम्भूतां पीडां दहतु मे